अथ सुदर्शनमङ्गलम्। मङ्गलं चक्रराजाय महे पद्मनाभकराम्भङ्गलम् काशीविप्नगुणशालिने मालिप्रमथनायास्तु महाधीराय मङ्गलम् अयास्तु ग्राहद्वेधाध्वकारिणे दिनाधीशतिरोधानकर्त्रे दीप्ताय मङ्गलम् चित्राकारस्वचाराय चित्तनिर्वृतिकारिणे नरकासुरसंहर्त्रे नानारूपाय मङ्गलम् चण्डास्त्राञ्चितदोर्दण्डखण्डितामरशत्रवे चामीकरनिभाङ्गाय चारुनेत्राय मङ्गलम् चैत्रासुरशिरोहर्त्रे चन्द्राह्लादकरायते श्रीमते चक्रराजाय श्रितार्तिघ्नाय मङ्गलम् पीताम्बरधरश्रग्वीकेयूरादिसुभूषितः श्रीचक्रराजो भगवान् नित्यं तनोतु मङ्गलम् वासवादिसु पूज्याय सर्वाभीष्टप्रदायिने दानवकुलकालाय सहस्राराय मङ्गलम्। अथ श्रीसुदर्शनगद्यम्। बहिरन्तस्तमच्छेदि ज्योतिर्वन्दे सुदर्शनम् येनाव्यागतसङ्कल्पं वस्तुलक्ष्मीधरं विदुः। जय जय श्रीसुदर्शन ब्रह्ममहाचक्रभूपालदेवदेव सन्तत साहित्य सुधा माधुरी झरीधुरीन स्वान्तोल्लासरसिक कविजन निकर श्रवण मनोहारि गुणाभिध सुधास्यन्ति सन्दोह सुन्दरमति विश्रानन परायण तिलशस्य शत्रुशरीर वैकल्य सन्दर्शन सञ्जात सम्मोद परम्परा कलित सम्पात सन्दर्भ निर्झरौघ सम्पूजित हरसञ्चय प्रकाशमान नवीन विद्रुमवल्ली मतल्लिका वेल्लित परिसर तरङ्गित ज्वालाषण्डमण्डित नेमि मण्डल निजनेमि अञ्जल ज्वनदनल ज्वालालीलाभिलास्य पल्लवित कोरकित कुसुमित पलित मल्लिका मतल्लिका जालवेल्लित सल्लकी भल्लातकी पालतमालसाल प्रमुख विविध विचित्र तरुषण्डमण्डित वन विजृम्भण दवदघन कराल ज्वालावली विलास वक्त्रज्वनधर मण्डल परिमण्डित निखिल सलिल निधि सलिल संभार सारंभ परिरंभन निपुण बडवान लघुमुघुमित प्रभापटल सदृश ज्वालाकलाप निर्मर्याद विजृम्भमान विमित प्रतापातप प्रोद्यत्ताप समृद्धित त्रिभुवनत्राण पंडित परितः प्रवृत्त लोलार्चिष्पटली विस्पष्टिताष्टापदी रेखाचिन्नितलम्बमान विलसत्पट्टांशकालिङ्गन स्वर्लोकद्रुमशाकिका प्रतिभट मधुरिपूल्लसद्बाहादण्ड विलग्न वैभव कनकविरचित कमनीय शलाकवदृश्यमान हार परम्परालङ्कृत दिव्यविग्रह समाश्रित जनविषज विश्राणित कनक काकल कलाचितका मुक्ताच्छत्र चामर पीठिका काञ्चन भृङ्गार कनक किरीट केयूर कर्णिका कुण्डल त्रिसर पञ्चसर हार हीराङ्गुलीयक कनकमुपवीत काञ्चीनूपुरा गजतुरगसुर सुन्दरी सकाश परिचारिका प्रमुख अनेक वस्तु निस्तुलैश्वर्य सम्पन्न स्वकीय तेजः पटल तिरस्कृत चण्डकिरण मण्डल प्रचण्ड भुजदण्ड कण्डूकृत समय जलधर घोर घोषाटोपलोभकृद्गर्जन तर्जनाधिकरण चरण निर्जर रिपुवधू वैधव्य विधान सन्नद्ध ज्वालामाला परिवृत।